तुष्यामि हर्षितस्मर शासनया काञ्चीपुरी कृतासनया स्वासनया सकलजगद् वासनया कलितशम्भरासनया प्रेमवती कम्पायां स्थेमवती यति मनस्सु भूमवती सामवती नित्यगिरा सोमवती शिरसि भाति हैमवती कौतुकिना कम्पायां कौसुमचापेन कीलितेनान्तः कुलदैवतेन महता कुड्मलमुद्रां धुनोतु नः प्रतिभां यूना केनापि मिलद्देहा स्वाहा सहायतिलकेन सहकारमूलदेशे संविद्रूपा कुटुम्बिनी रमते कुसुमशरगर्वसम्पत् कोशगृहं भाति काञ्चीमध्यदेशगतं स्थापितमस्मिन् कथमपि गोपितमन्तर्मया मनोरत्नं दग्धषड्वारण्यं दरदलितकुसुम्बसंहृतारुण्यं कलये नवतारुण्यं कम्पातटसीमि किमपि कारुण्यम् अधिकाञ्चिवर्धमानाम् अतुलां करवाणि पारणामक्ष्णोः आनन्दपाकभेदाम् अरुणिमपरिणामगर्वपल्लवितां भानसृणिपाशकार्मुक पाणिममुं कमपि कामपीठगतं येन धर कोणचूडं शोणिमपरिपाकभेदमाकलये किं वा फलति ममान्यैः बिम्बातरचुम्बिमन्दहासमुखी सम्पादकरी तमसाम् अम्बा जागर्ति मनसि कामाक्षी मञ्चे सदाशिवमये परशिवमयललितपौष्पपर्यङ्के आदिचक्रमध्यमास्ति कामाक्षी नाम किमपि मम भाग्यम्। रक्ष्योऽस्मि हि कामपीठी लासिकया घनकृपाम्भुरासिकया श्रुतियुवति कुन्तली मणिमालिकया तुहिनशैलबालिकया लीये पुरहरजाये माये तव तरुणपल्लवच्छाये चरणे चन्द्राभरणे काञ्चीशरणे नतार्धि संहरणे मूर्तिमती मुक्तिबीजे मूर्ध्नि स्तभकितचकोरसाम्राज्ये मोदितकम्पाकूले मुहुर्मुहुर्मनसि मुमुदिशास्माकं वेदमयीं नादमयीं बिन्दुमयीं परपदोऽध्यदिन्दुमयीं मन्त्रमयीं तन्त्रमयीं प्रकृतिमयीं नौमि विश्वविकृतिमयीं पुरमतनपुण्यकोटि पुञ्जितकविलोकसूक्तिरसधाटी मनसि मम कामकोटि विहरतु करुणा विपाकपरिपाटी कुटिलं चटुलं पृथुलं मृदुलं कचनयन जगनचरणेषु अवलोकितमवलम्बितम् अधिकं पातटममेयमस्माभिः प्रत्यङ्मुख्या दृष्ट्या प्रसाददीपाङ्कुरेण कामाक्ष्याः पश्यामि निस्तुलमहो पचेलिमं किमपि परशिवोल्लासं विध्ये विधातृविषये कात्यायनी कालिकामकोटिकले भारति भैरवि भद्रे शाकिनि शाम्भवि शिवे स्तुवे भवती मालिनि महेशचालिनि काञ्चीकेलिनि विपक्षकालिनि ते शूलिनि विद्रुमशालिनि सुरजनपालिनि कपालिनि नमोऽस्तु। देशिक इति किं शङ्के। तत्तादृक्तवनुतरुणिमोन्मेषः कामाक्षि शूलपाणेः कामागमसमय यज्ञदीक्षायाम्। वेदण्डकुम्भडम्भर वैतण्डिककुचभरार्तमध्याय कुङ्कुमरुचे नमस्यां शङ्करनयनामृताय रचयामः अधिकाञ्चितमणिकाञ्चन काञ्चीम् अधिकाञ्चि काञ्चिदद्राक्षम् अवनत जनानुकम्पाम् अनुकम्पानुकूलमस्मदनुकूलाम् परिचितकम्पातीरं पर्वतराजन्यसुकृतसन्नाहं परगुरुकृपया वीक्षे परमशिवोत्सङ्गमङ्गलाभरणं दग्धमदनस्य शम्भोः प्रतीयसीं ब्रह्मचर्यवैदग्धीं तव देवि तरुणिमश्री चतुरिमपाको न चक्षमे मातः मदजलतमालपत्रा वसनितपत्राकराधृतकनित्रा विहरति पुलिन्दयोषा गुञ्जाभूषा फणीन्द्रकृतवेषा अङ्गेषु किनिगीते कौतुकिनी परिसरे च गायकिनी जयसि सविधे अम्ब भैरवमण्डलिनी श्रवसि शङ्खकुण्डलिनी। प्रणतजनतापवर्गा कृतबहुसर्गा ससिंह संसर्गा कामाक्षि मुदितवर्गा हतरिपुवर्गा त्वमेव सा दुर्गा। श्रवणचलद्वेतण्डा समरोद्धण्डा धुतासुरशिखण्डा देवी कलितान्त्रषण्डा धृतनरमुण्डा त्वमेव चामुण्डा। उर्वीधरेन्द्रकन्ये दर्वीभरितेन भक्तपूरेण गुर्वीमकिञ्चनार्तिं कर्वी कुरुषे त्वमेव कामाक्षी। ताडितरिपुपरिपीडन भयहरण निपुणहलमुसला क्रोडपतिभीषणमुखी क्रीडसि जगति त्वमेव कामाक्षी। स्मरमतनवरणलोला मन्मतहेला विलासमनिशाला कनकरुचिचौर्यशीला त्वमम्भ बाला कराब्जधृतमाला विमलपटी कमलकुटी पुस्तकरुद्राक्षशस्तहस्तपुटी कामाक्षी पक्ष्मलाक्षी कलितविपञ्चि विभासि वैरिञ्चि कुङ्कुमरुचिपिङ्गम् असृग्पिङ्किलमुण्डालिमण्डितं मातः जयति तव रूपदेयं जपपटपुस्तकवराभयकराब्जं कनकमणिकलितभूषां कालाय सकलहशीलकान्तिकलां कामाक्षी शीलये त्वां कपालशूलाभिरामकरकमलां लोहितिमपुञ्जमध्ये मोहितभुवने मुधा निरीक्षन्ते। वदनं तव कुचयुगलं काञ्ची सीमां च केऽपि कामाक्षी। जलदिद्विगुणित हुतवः दिशाधिनेश्वरकलाश्विनेयदलैः नलिनैर्महेशि गच्छसि सर्वोत्तरकरकमलदलम् अमलम्। सत्कृतदेशिकचरणाः सबीजनिर्बीजयोगनिःश्रेण्या अपवर्गसौधवलभीम् आरोहन्त्यम्बकेऽपि तव कृपया। अन्तरपि बहिरपि त्वं जन्तु ततेरन्तकान्तकृदहन्ते चिन्तितसन्तानवतां सन्ततमपि तन्तनीषि महिमानम्। कलमञ्जुलवाघनुमित गलपञ्जरगतशुकग्रौहत्कण्ठ्यात् अम्बरतनाम्भरं ते बिम्बफलं शम्भरारिनान्यस्तं। जय जय जगदम्ब शिवे जय जय कामाक्षि जय जया त्रिसुते जय जय महेश दयिते जय जय चिद्गगनकौमुदीधारे। आर्याशतकं भक्त्या पठताम् आर्या कटाक्षेण निस्सरति वदनकमलाद् वाणी पीयूषधोरणी दिव्या। ॐ इति आर्याशतकं सम्पूर्णम्। ॐ श्री जगदम्बार्पणमस्तु। तुष्यामि हर्षितस्मर शासनया काञ्चीपुरी कृतासनया स्वासनया सकलजगदे वासनया कलितशम्भरासनया प्रेमवती कम्पायां स्थेमवती यति मनस्सु भूमवती सामवती नित्यगिरा सोमवती शिरसि भाति हैमवती कौतुकिना कम्पायां कौसुमचापेन कीलितेनान्तः कुलदैवतेन महता कुड्मलमुद्रां दुनोतु नः प्रतिभां। यूना केनापि मिलद्देहा स्वाहा सहायतिलकेन सहकारमूलदेशे संविद्रूपा कुटुम्बिनी रमते। कुसुमशरगर्वसम्पत् कोशगृहं भाति काञ्चीमध्यदेशगतं स्थापितमस्मिन् कथमपि गोपितमन्तर्मया मनोरत्नं दग्धषड्वारण्यं दरदलितकुसुम्बसंहृतारुण्यं कलये नवतारुण्यं कम्पातटसीमि किमपि कारुण्यम् अधिकाञ्चि वर्धमानाम् अतुलां करवाणि पारणामक्ष्णोः आनन्दपाकभेदाम् अरुणिमपरिणामगर्वपल्लवितां बाणसृणिपाशकार्मुक पाणिममुं कमपि कामपीठगतं येन धर कोणचूडं शोणिमपरिपाकभेदमाकलये। किं वा फलति ममान्यैः बिम्बातरचुम्बिमन्दहासमुखी सम्पादकरी तमसाम् अम्बा जागर्ति मनसि कामाक्षी। मञ्चे सदाशिवमये परशिवमयललितपौष्पपर्यङ्के आदिचक्रमध्यमास्ते कामाक्षी नाम किमपि मम भाग्यम्। रक्ष्योऽस्मि कामपीठी लासिकया घनकृपाम्भुरासिकया श्रुतियुवति कुन्तली मणिमालिकया तुहिनशैलबालिकया लीये पुरहरजाये माये तव तरुणपल्लवच्छाये चरणे चन्द्राभरणे काञ्ची शरणे नतार्धि संहरणे मूर्तिमती मुक्तिबीजे मूर्ध्नि स्तभकितचकोरसाम्राज्ये मोदितकम्पाकूले मुहुर्मुहुर्मनसि मुमुदिशास्माकं वेदमयीं नादमयीं बिन्दुमयीं परपदोऽध्यदिन्दुमयीं मन्त्रमयीं तन्त्रमयीं प्रकृतिमयीं नौमि विश्वविकृतिमयीं पुरमतन पुण्यकोटि पुञ्जितकविलोकसूक्तिरसधाटी मनसि मम कामकोटि विहरतु करुणा विपाकपरिपाटी। कुटिलं चटुलं पृथुलं मृदुलं कचनयन जगनचरणेषु अवलोकितमवलम्बितम् अधिकं पातटममेयमस्माभिः। प्रत्यङ्मुख्या दृष्ट्या प्रसाददीपाङ्कुरेण कामाक्ष्याः पश्यामि निस्तुलमहो पचेलिमं किमपि परशिवोल्लासं विद्धे विधातृविषये कात्यायनी कालिकामकोटिकले भारति भैरवि भद्रे शाकिनि शाम्भवि शिवे स्तुवे भवती मालिनि महेश चालिनि काञ्ची केलिनि विपक्षकालिनि ते शूलिनि विद्रुमशालिनि सुरजनपालिनि कपालिनि नमोऽस्तु। देशिक इति किं शङ्के तत्तादृक्तवनु तरुणिमोन्मेषः कामाक्षि शूलपाणेः कामागमसमय यज्ञदीक्षायां वेदण्डकुम्भडम्भर वैतण्डिककुचभरार्तमध्याय कुङ्कुमरुचे नमस्यां शङ्करनयनामृताय रचयामः। अधिकाञ्चितमणिकाञ्चन काञ्चीम् अधिकाञ्चि काञ्चिदद्राक्षम् अवनत जनानुकम्पाम् अनुकम्पानुकूलमस्मदनुकूलाम् परिचितकम्पातीरं पर्वतराजन्यसुकृतसन्नाहं परगुरुकृपया वीक्षे परमशिवोत्सङ्गमङ्गलाभरणं दग्धमदनस्य शम्भोः प्रतीयसीं ब्रह्मचर्यवैदग्धीं तव देवि तरुणिमश्री चतुरिमपाको न चक्षमे मातः। मदजलतमालपत्रा वसनितपत्राकराधृतकनित्रा विहरति पुलिन्दयोषा गुञ्जाभूषा फणीन्द्रकृतवेषा अङ्गेषु किनिगीते कौतुकिनी परिसरे च गायकिनी जयसि सविधे अम्ब भैरवमण्डलिनी श्रवसि शङ्खकुण्डलिनी प्रणतजनतापवर्गा कृतबहुसर्गा ससिंह संसर्गा कामाक्षि मुदितवर्गा हतरिपुवर्गा त्वमेव सा दुर्गा। श्रवणचलद्वेतण्डा समरोद्धण्डा धुतासुरशिखण्डा देवी कलितान्त्रषण्डा धृतनरमुण्डा त्वमेव चामुण्डा। उर्वीधरेन्द्रकन्ये दर्वीभरितेन भक्तपूरेण गुर्वीम किञ्चनार्तिं कर्वी कुरुषे त्वमेव कामाक्षी। ताडितरिपुपरिपीडन भयहरण निपुणहलमुसला क्रोडपतिभीषणमुखी क्रीडसि जगति त्वमेव कामाक्षी। स्मरमतनवरणलोला मन्मतहेला विलासमनिशाला कनकरुचिचौर्यशीला त्वमम्भ बाला कराब्जधृतमाला विमलपटी कमलकुटी पुस्तकरुद्राक्षशस्तहस्तपुटी कामाक्षी पक्ष्मलाक्षी कलितविपञ्चि विभासि वैरिञ्चि कुङ्कुमरुचिपिङ्गम् अश्रुपिङ्किलमुण्डालिमण्डितं मातः जयति तव रूपदेयं जपपटपुस्तकवराभयकराब्जं कनकमणिकलितभूषां कालाय सकलहशीलकान्तिकलां कामाक्षी शीलये त्वां कपालशूलाभिरामकरकमलां लोहितिमपुञ्जमध्ये मोहितभुवने मुधा निरीक्षन्ते वदनं तव कुचयुगलं काञ्ची सीमां च केऽपि कामाक्षी। जलदिद्विगुणित हुतवः दिशाधिनेश्वर कलाश्विनेयधलैः नलिनैर्महेशि गच्छसि सर्वोत्तरकरकमलधलम् अमलम्। सत्कृतदेशिकचरणाः सबीजनिर्बीजयोगनिःश्रेण्या अपवर्गसौधवलभीम् आरोहन्त्यम्ब केऽपि तव कृपया अन्तरपि बहिरपि त्वं जन्तु ततेरन्तकान्तकृदहन्ते चिन्तितसन्तानवतां सन्ततमपि तन्तनीषि महिमानं कलमञ्जुलवाघनुमित गलपञ्जरगतशुकग्रौहत्कण्ठ्यात् अम्बरतनाम्भरं ते बिम्बफलं शम्भरारिनान्यस्तं जय जय जगदम्ब शिवे जय जय कामाक्षि जय जया त्रिसुते जय जय महेश दयिते जय जय चिद्गगनकौमुदीधारे। आर्याशतकं भक्त्या पठता आर्या कटाक्षेण निस्सरति वदनकमलाद् वाणी पीयूषधोरणि दिव्याम्। ॐ इति आर्याशतकं सम्पूर्णम्। ॐ श्री जगदम्बार्पणमस्तु।